प्रधानमंत्री श्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यपरान्तर्जालीय माध्यमेन मध्यप्रदेशे प्रधानमंत्री निर्धन कल्याण योजनायाः लाभार्थिभिः समं संवादं विधास्यति। मुख्यमंत्री शिवराज सिंह चौहानः राज्यपाल मंगूभाई पटेलः अपि अस्मिन् अवसरे समुपस्थितौ भविष्यतः। प्रधानमंत्री नरेंद्र मोदी लोकल गोज ग्लोबल मेक इन इंडिया फॉर द वर्ल्ड इत्यस्य कृते आह्वानं कृतवान्। विदेशेषु भारतीय अभियान प्रमुखैः देशस्य व्यापारिभिः सह संवादं कृतवान्। संवाद अन्तर्गतं प्रधानमंत्री निर्यात संवर्धनाय मूलयोजनाः संसूचितवान्। कोरोना महामारीं विरुध्य संघर्षे भारतेन ऐतिहासिक उपलब्धिः प्राप्ता। देशे सूच्यौषधाभियाने 50 कोटितः अपि अधिकानि सूच्यौषधानि वितरितानि। प्रधानमंत्री आशां प्रकटितवान् यत् सबको मुफ्त वैक्सीन अभियान अन्तर्गतं सूच्यौषध अभियाने अधिका गतिः समायास्यति। भारतस्य अध्यक्षतायां संयुक्तराष्ट्रसुरक्षापरिषदः उपवेशनं समायोजितम्। एतत् अन्तर्गतं भारतेन अफगानिस्तान स्थितौ स्वीयाः विचाराः प्रकटिताः। युद्धग्रस्तदेशे तालिबानस्य हिंसां निध्याय व्यापक संघर्षविरामे बलं च दत्तम्। सप्तमः राष्ट्रीय हस्तशिल्प दिवसः अद्य। केन्द्रीय वस्त्रमन्त्री पीयूष गोयलः अस्मिन् अवसरे कर्मिणः सम्बोधयिष्यति। अस्य सशक्तीकरणाय नैकासां परियोजनाम् उद्घाटनमपि करिष्यति। क्रीडावार्तासु टोक्यो ओलंपिक स्पर्धासु भल्लक्षेप क्रीडकः नीरज चोपड़ा, गोल्फ क्रीडिका अदिति अशोकः, मल्लः बजरंग पूनिया च स्वस्पर्धासु स्पर्धिष्यन्ते। एतासु स्पर्धासु पदकप्राप्त्याशा अपि सबला अस्ति। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्री श्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यपरान्तर्जालीय माध्यमेन मध्यप्रदेशे प्रधानमंत्री निर्धन कल्याण योजनायाः लाभार्थिभिः समं संवादं विधास्यति। मुख्यमंत्री शिवराज सिंह चौहानः राज्यपाल मंगूभाई पटेलः अपि अस्मिन् अवसरे समुपस्थितौ भविष्यतः। मध्यप्रदेशे अद्य प्रधानमंत्री निर्धन कल्याण योजना दिवसरूपे समायोजयिष्यते। अस्मिन् कार्यक्रमे उत्तराखण्ड, हिमाचल प्रदेश, अरुणाचल प्रदेश, असम, त्रिपुरा, हरियाणा, गोवा एतेषां राज्यानां खाद्य विभागानां मन्त्रिणः अधिकारिणश्च समुपस्थिताः भविष्यन्ति। राज्ये अस्मिन् अवसरे नैके जनजागरण कार्यक्रमाः समारब्धाः भविष्यन्ति, येन एतत् सुनिश्चितं स्यात् यत् अस्य कार्यक्रमस्य लाभग्रहणे न कोऽपि लाभार्थी वञ्चितः स्यात्। अवधेयास्पदं यद् राज्यस्य प्रायशः 4 कोटि लाभार्थिनः प्रधानमंत्री निर्धन कल्याण योजनान्तर्गतं निःशुल्क अन्नं प्राप्नुवन्ति। सममेव राज्ये प्रायशः 25,000 आपणानि एतत् योजनान्तर्गतं लाभार्थिभ्यः अन्न वितरणे संलग्नानि सन्ति। प्रधानमंत्री नरेंद्र मोदी लोकल गोज ग्लोबल मेक इन इंडिया फॉर द वर्ल्ड इत्यस्य कृते आह्वानं कृतवान्। प्रधानमंत्री नरेंद्र मोदी विदेशेषु भारतीय अभियान प्रमुखैः देशस्य व्यापारिभिः सह संवादं कृतवान्। संवाद अन्तर्गतं प्रधानमंत्री निर्यात संवर्धनाय मूलयोजनाः संसूचितवान्। असौ प्रोक्तवान् यत् निर्यातं सममेव निवेश संवर्धनाय प्रयासाः निरन्तरमेव विधीयन्ते। अनुचितकरैः मुक्तिः सर्वकारस्य प्रतिबद्धतां दर्शयति। भारत ने रिट्रोस्पेक्टिव टैक्सेशन से मुक्ति का जो फैसला लिया है वो हमारा कमिटमेंट दिखाता है, पॉलिसीज में कंसिस्टेंसी दिखाता है। ये सभी निवेशकों को स्पष्ट संदेश देता है कि आगे बढ़ता हुआ भारत न सिर्फ नई संभावनाओं के द्वार खोल रहा है, बल्कि भारत की निर्णायक सरकार अपने वायदे भी पूरे करने की इच्छा शक्ति रखती है। प्रधानमंत्री नरेंद्र मोदी एताम् उपलब्धिम् अभिलक्ष्य आशां प्रकटितवान् यत् शीघ्रमेव प्रत्येकः जनः सूच्यौषधं प्राप्स्यति।
प्रधानमन्त्री ट्वीट माध्यमेन प्रोक्तवान् यत् सम्प्रति कोविड महामारीं विरुध्य सूच्यौषध अभियाने तीव्रा गतिः समागता। साम्प्रतं यावत् देशे 50 कोटितः अपि अधिकाः जनाः सूच्यौषधं प्राप्तवन्तः। प्रधानमन्त्री आशां प्रकटितवान् यत् सबको मुफ्त वैक्सीन अभियान अन्तर्गतं सूच्यौषध अभियाने अधिका गतिः समायास्यति। कोरोना महामारीं विरुध्य संघर्षे भारतेन ऐतिहासिक उपलब्धिः प्राप्ता। देशे सूच्यौषधाभियाने 50 कोटितः अपि अधिकानि सूच्यौषधानि वितरितानि। प्रथमं 10 कोटि सूच्यौषधानि 85 दिवसेषु वितरितानि आसन्, तथा च 40 कोटितः 50 कोटि सूच्यौषधानि केवलं 20 दिवसेषु वितरितानि। सप्तमः राष्ट्रीय हस्तशिल्प दिवसः अद्य। केन्द्रीय वस्त्रमन्त्री पीयूष गोयलः अस्मिन् अवसरे कर्मिणः सम्बोधयिष्यति। अस्य सशक्तीकरणाय नैकासां परियोजनानाम् उद्घाटनमपि करिष्यति। भारतस्य अध्यक्षतायां संयुक्तराष्ट्रसुरक्षापरिषदः उपवेशनं समायोजितम्। एतत् अन्तर्गतं भारतेन अफगानिस्तानस्थितौ स्वीयाः विचाराः प्रकटिताः। युद्धग्रस्तदेशे तालिबानस्य हिंसां निध्याय व्यापकसङ्घर्षविरामे बलं च दत्तम्। संयुक्तराष्ट्राय भारतस्य राजदूतः TS तिरुमूर्तिः प्रोक्तवान् यत् अफगानिस्ताने वर्तमानपरिस्थितयः गभीरचिन्ताविषयः अस्ति। असौ एतदपि प्रोक्तवान् यत् अस्मिन् संघर्षे धार्मिक जातीय अल्पसंख्यकाः, छात्राः, सुरक्षाबलानि, शासकीय महिलाः, पत्रकाराः, मानवाधिकार कार्यकर्तारः, युवानः च मुख्यरूपेण हिंसाग्रस्ताः सन्ति। If the peace process is to be successful, then it is necessary to ensure that the Taliban engage in negotiations in good faith, eschew the path of violence, sever ties with the Al-Qaeda and other terrorist organizations, and fully commit itself towards reaching a political solution. Violence and military threat cannot be used to strengthen the negotiating position. A tangible demonstration of this commitment is required. संसदः सदनद्वयस्यापि कार्यान्वयनं पेगासस् प्रकरणं समेत्य नूतन कृषिविधिं सहितेषु विभिन्न प्रकरणेषु विपक्षस्य कोलाहलकारणेन बाधितम्। लोकसभायाः कार्यजातं सममेव राज्यसभायाः कार्यजातम् आदिनं स्थगितम्। लोकसभायाः उपवेशनस्य आरम्भे एव कांग्रेस, तृणमूल कांग्रेस, DMK, अकाली दल, राष्ट्रवादी कांग्रेस पार्टी, वामदलानि समेत्य अन्यदलानां सदस्याः प्रशासनविरुध्य उद्घोषयन्तः मध्ये सदनं समागताः। लोकसभाध्यक्षः ओम बिर्लाः कोलाहलमध्ये प्रश्नकालं चालयितुं प्रयत्नम् अकरोत्, तथा च विरोधं कुर्वन्तः सदस्याः वारं वारं सदनस्य कार्यं समुचितरीत्या चालयितुं विनिवेदिताः। राज्यसभायाम् अपि कोलाहलविषये समाना स्थितिः अवर्तत। विपक्षस्य कोलाहलमध्ये लोकसभायां कराधान विधि संशोधन विधेयकं 21 सदने ध्वनिमतेन चर्चां विना एव पारितम्। बार बार सरकार में, चाहे वो पीयूष गोयल जी हो राज्यसभा से या प्रहलाद जोशी जी हो, बार बार मांग रहे हैं कि आ जाओ, हम बात करने के लिए तैयार हैं। फिर भी हमें बोलते हैं दबाव में प्रयास कर रही हूँ। थोड़ा उनका रिकॉर्ड भी निकाल कर देखें। क्यों? मैं क्योंकि दक्षिण भारत से हूँ, मैं ये बात भी बोलूँ, 2014 में AP रीऑर्गेनाइजेशन एक्ट कैसे पास हुआ जी? जरा ऑपोजिशन पार्टी उसके ऊपर भी चिंता करें, उसके बाद बात करें। सममेव लोकसभायां केन्द्रीय विश्वविद्यालय संशोधन विधेयकं 21 पारितम्। अस्मिन् विधेयके लद्दाखे सिन्धु केन्द्रीय विश्वविद्यालय निर्माणस्य प्रस्तावः अस्ति। विद्यालय स्थापना करना है। सभापति महोदय, मैं सौभाग्यशाली हूं, इस पवित्र काम को करने का आपकी अनुमति से मौका मिला और इस पवित्र सदन में हम इसको प्रस्तावित करते हैं।
टोक्यो ओलंपिक स्पर्धासु भल्लक्षेप क्रीडकः नीरज चोपड़ा, गोल्फ क्रीडिका अदिति अशोकः, मल्लः बजरंग पूनिया च स्वस्पर्धासु स्पर्धिष्यन्ते। एतासु स्पर्धासु पदकप्राप्ति आशा अपि सबलास्ति। भारताय पदकविजयस्य त्रयः भिन्नाः अवसराः सन्ति। गोल्फ क्रीडिका अदिति अशोकः ओलंपिक क्रीडासु आश्चर्यजनकरूपेण पदकप्राप्तिः दिशि अग्रेसरा दरीदृष्टाः। अदिति अशोकः भारतस्य एव दीक्षा डागरेण सह महिला व्यक्तिगत स्पर्धायाः चतुर्थे अन्तिमे चरणे च भागं ग्रहीष्यति। नॉटिंघमस्य ट्रेंट ब्रिजे भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः निकष क्रिकेट स्पर्धायाः प्रथमस्पर्धायाः तृतीयदिवसक्रीडा वर्षाकारणेन बाधिता। इतः पूर्वम् इंग्लैंडस्य जोडी डॉम सिबली रोरी वंशाभ्यां द्वितीयपर्याये 25 धावनाङ्काः समार्जिताः। भारतेन प्रथमपर्याये 78-200 धावनाङ्काः समार्जिताः आसन्। भारतस्य पर्याये KL राहुलः रवीन्द्र जडेजा अर्धशतकीय प्रदर्शनं कृतवन्तौ। प्रियाः दर्शकाः, वार्तावलीति साप्ताहिक कार्यक्रमस्य प्रसारणम् अद्य सायं 6 वादने, पुनः प्रसारणं च श्वः 7:30 वादने भविष्यति। न त्वं स्तुत्यो विविधवचनैर्न त्वमेको गुणस्ते। सितारों का आंगन होगा, रिमझिम बरसता सावन होगा। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।